स्तोत्रम्। श्रीनारायण उवाच राधारासेश्वरी रासवासिनी रसिकेश्वरी कृष्णप्राणधिका कृष्णप्रिया कृष्णस्वरूपिणी कृष्णवामाङ्गसम्भूता परमानन्दरूपिणी कृष्णा वृन्दावनी वृन्दावनविनोदिनी चन्द्रावली चन्द्रकान्ता शरच्चन्द्रप्रभानना नामान्येतानि साराणि तेषामभ्यन्तराणि च राधेत्येवं च संसिद्धौ राकारो दानवाचकः स्वयं निर्वाणदात्रीया सा राधा परिकीर्तिता रासेश्वरस्य पत्नीयन्तेन रासेश्वरी स्मृता रासे च वासो यस्याश्च तेन सा रासवासिनी सर्वासां रसिकानां च देवी नामीश्वरी परा प्रवदन्ति पुरा सन्तस्तेन तां रसिकेश्वरीम् प्राणाधिका प्रेयसी सा कृष्णस्य परमात्मनः कृष्णप्राणाधिका सा च कृष्णेन परिकीर्तिता कृष्णस्याति प्रिया कान्ता कृष्णो वास्याः प्रियः सदा सर्वैर्देवगणैरुक्ता तेन कृष्णप्रिया स्मृता कृष्णरूपं सन्निधातुं या शक्ता चावलीलया सर्वांशे कृष्णसदृशी तेन कृष्णस्वरूपिणी वामाङ्गार्धेन कृष्णस्य या सम्भूता परा सती कृष्णवामाङ्गसम्भूता तेन कृष्णेन कीर्तिता परमानन्दराशिश्च स्वयं मूर्तिमती सती श्रुतिभिः कीर्तिता तेन परमानन्दरूपिणी कृषिमोक्षार्थवचनोन्नयेवोत्कृष्टवाचकः आकारोदातृवचनस्तेन कृष्णा प्रकीर्तिता अस्ति वृन्दावनं यस्यास्तेन वृन्दावनी स्मृता वृन्दावनस्याधिदेवी तेन वाथ प्रकीर्तिता सङ्घसखीनां वृन्दस्यात् अकारोऽप्यस्ति वाचकः सखिवृन्दोऽस्ति यस्याश्च सा वृन्दा परिकीर्तिता वृन्दावने विनोदश्च स्तोस्याह्यस्ति च तत्र वै वेदा वदन्ति तान् तेन वृन्दावनविनोदिनीम् नखचन्द्रावली वक्त्रचन्द्रोऽस्ति यत्र सन्ततम् तेन चन्द्रावली सा च कृष्णेन परिकीर्तिता कान्तिरस्ति चन्द्रतुल्या सदा यस्यादिवानिशम् सा चन्द्रकान्ता हर्षेण हरिणा परिकीर्तिता शरच्चन्द्रप्रभा यस्याश्चाननेऽस्ति दिवानिशम् मुनिना कीर्तिता तेन शरच्चन्द्रप्रभानना इदं षोडश नामोक्तम् अर्थव्याख्यानसंयुतम् नारायणेन यद्दत्तम् ब्रह्मणेनाभिपङ्कजे ब्राह्मणा च पुरा दत्तम् धर्माय जनकाय मे धर्मेण कृपया दत्तम् मह्यमादित्यपर्वणि पुष्करे च महातीर्थे पुण्या हे देव संसदि राधा प्रभाव प्रस्तावे सुप्रसन्नेन चेतसा इदं स्तोत्रम् महापुण्यम् तुभ्यम् दत्तम् महामुने निन्दकाय वैष्णवाय न दातव्यम् महामुने या
जीवमिदं स्तोत्रं त्रिसन्ध्यः पठेन्नरः राधा माधवयोः पादपद्मे भक्तिर्भवेदिह अन्ते लभेत्तयोर्दास्यं शश्वत् सहचरो भवेत् अणिमादिकसिद्धिं च सम्प्राप्य नित्यविग्रहम् व्रतदानोपवासैश्च सर्वैर्नियमपूर्वकैः चतुर्णां चैव वेदानां पाठैः सर्वार्थसंयुतैः सर्वेषां यज्ञतीर्थानां करणैर्विधिबोधितैः प्रदक्षिणेन भूमेश्च कृत्स्नायायैव सप्तधा शरणागतरक्ष्यायां यज्ञानां ज्ञानदानतः देवानां वैष्णवानां च दर्शनेनापि यत्फलम् तदेव स्तोत्रपाठस्य कलान्नाधति षोडशीम् स्तोत्रस्यास्य प्रभावेण जीवन्मुक्तो भवेन्नरः इति श्री ब्रह्मवैवर्तपुराणे श्रीनारायणकृत श्रीराधा षोडशनाम स्तोत्रम् सम्पूर्णम्।